ॐ भौमाय स्वाहा। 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 ॐ उद्विदिशवाग्ने प्रतिजाग्रहीतुमिष्टय पूर्ते शकुं श्रेयधामयं च अस्मिन् सदस्ते अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत। ॐ बुधाय स्वाहा। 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 ॐ बृहस्पते अतियदर्जो अरेहाद्युमद्विभाति कृतुमजनेघु जद्दीदयश्च वसरत प्रजात तस्मा सुद्रविणं देहि चिद्रह्म। ॐ बृहस्पतये स्वाहा। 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 ॐ हन्नात् परिसृतो रसं ब्रह्मणा व्यपिबत्सत्रं वयः सोमं प्रजापतिः ऋतेन सत्यमिन्द्रियं विपान घोषुक्रमं दश इन्द्रियेन्द्रियमिदं वयो मृतं मधु। ॐ शुक्राय स्वाहा। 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 ॐ शन्नो देवीरविष्ट आपो भवन्तु वेदै संझोरविश्रवन्तु नः। ॐ शनिश्चराय स्वाहा। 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 ॐ कयांश्चित्र भुवदूति आज ॐ कया भुवदूति सखा। ॐ राहवे स्वाहा। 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 ॐ महाकेतुं कृण्वन्न केतवे वेशोमर्जा अवेघजे समुखद्विरजा यथाः। ॐ केतवे स्वाहा। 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 ॐ ईश्वराय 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 स्वाहा। ॐ ओमायै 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 स्वाहा। ॐ स्कन्दाय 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 स्वाहा। ॐ विष्णवे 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 स्वाहा। ॐ ब्रह्मणे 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 स्वाहा। ॐ इन्द्राय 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 स्वाहा। ॐ यमाय स्वाहा। ॐ यमाय स्वाहा। ॐ यमाय स्वाहा। ॐ यमाय स्वाहा।